लक्ष्मीपते तं रजोगं स्मरामि। लक्ष्मीपते तं रजोगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय जेषामिन्दीवरस्य हृदयस्थो जनार्दन। यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धर तत्र श्री विजयोद्भूति ध्रुवा नीतिर्मती मम। अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं। स्मृते सकलकल्याण महाजनं यत्र जायते पुरुषं तामद नित्य प्रयामि शरणं हरे। सर्वेष्वारम्भ कार्येषु तयस्त्रिभुवनेश्वरा देवादिसन्तु न सिद्धि ब्रह्मेशान।